इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। सर्वोच्च न्यायालयः प्रोक्तवान् यत् निर्वाचनायोगेन मतदातृसूच्यां कृतं संशोधनं संविधानस्य जनादेशानुगुणं वर्तते, परञ्च न्यायालयेन अभ्यासस्य समये प्रश्नचिह्नं समुत्थापितम्। केन्द्रीय वित्तमन्त्री निर्मला सीतारमणवर्या एतद् विषयं प्रकाशितवती यत् बैंक क्षेत्राण्यतिरिच्य वित्तीय संस्थानानां ऋण प्रतिग्रहणस्य प्रथाः निष्पक्षतया सहानुभूतिपूर्णतया सम्मानजनकरूपेण च सञ्चालिताः कर्तव्याः। प्रवर्तन निदेशालय अवैध द्यूत क्रीडानुप्रयोगान् कथितरूपेण समर्थयितुं 29 संख्याकान् अभिनेत्रीन् प्रभावशालिनः जनान् यूट्यूब इत्यस्य विविध वाहिनीनां सञ्चालकान् च विरुध्य धनशोधनस्य आरोपं प्रख्यापितवान्। ऋतुविज्ञान विभागेन मध्यप्रदेश छत्तीसगढ़ विदर्भ राज्येषु अग्रिमयोः दिवसद्वयोः वज्रपातेन सह प्रचण्डवृष्टेः ऑरेंज अलर्ट इति नारंगवर्णीय सञ्चेतना प्रसारितास्ति। अतिवृष्टिकारणेन गुरुग्रामे अव्यवस्था सञ्जाता। अपि च भारत इंग्लैण्डयोर्मध्ये तृतीया टेस्ट क्रीडा स्पर्धा लन्दनस्य लॉर्ड क्रीडाङ्गणे प्रचलति। अथ वार्ताः विस्तरेण। सर्वोच्च न्यायालयः अद्य प्रोक्तवान् यत् बिहारे निर्वाचनायोगेन मतदातृसूच्यां कृतं संशोधनं संविधानस्य जनादेशानुगुणं वर्तते, परञ्च न्यायालयेन विशिष्ट गहन संशोधनस्य समयं विरुध्य प्रश्नचिह्नं समुत्थापितमस्ति। न्यायालयेन न्यायिकपक्षस्य सुरक्षायै आधार अन्य निर्वाचनप्रपत्राणि अपि नागरिकतायाः सत्यापनाय स्वीकर्तुं निर्वाचनायोगः कथितः अस्ति। न्यायालयेन पृष्टम् अस्ति यत् किमर्थम् एषः अभ्यासः बिहार विधानसभा निर्वाचनैः सह प्रयुज्यते, अपि च निर्वाचनातिरिच्य सम्पूर्णदेशाय किमर्थं न कर्तुं शक्यते। न्यायमूर्तिः सुधांशु धूलिया, न्यायमूर्ति जयमाल्या बागची इत्यनयोः पीठेन टिप्पणी कृता अस्ति यत् नागरिकतान्वीक्षणम् अधिकृत्य निर्वाचन निकायेन पूर्वमेव अस्मिन् विषये कार्याचरणं विधातव्यम् आसीत्। याचिकाकर्तृभिः विशिष्ट गहन संशोधनस्य सत्यापनसूच्याः आयोगेन कृतम् आधार कार्ड इत्यस्य निष्कासनम् उद्दिश्य प्रश्नचिह्नम् उत्थापितम् अस्ति। निर्वाचन निकायेन तर्कं प्रदत्तमस्ति यत् भारते मतदातृणां नागरिकतायाः सत्यापनम् आवश्यकं वर्तते, अत एव आधार इत्यस्य उपयोगः नागरिकतायाः प्रमाणत्वेन न कर्तुं शक्यते। अस्मिन् विषये न्यायालयेन टिप्पणी कृता यत् निर्वाचन निकायेन विशिष्ट गहन संशोधनस्य अन्तर्गतं नागरिकतायाः सत्यापनं कर्तुं पूर्वमेव कार्यं विधातव्यम् आसीत्। शीर्ष न्यायालयेन इदमपि कथितं यत् नागरिकतायाः विषयः गृहमन्त्रालयाधीनम् अस्ति। अस्मिन् प्रकरणे अग्रिमः न्यायिकश्रवणम् आगामि 28 दिनाङ्के भविष्यति। सोमवासरे शीर्ष न्यायालयेन बिहारे आयोगस्य विशिष्ट गहन संशोधनं विरुध्य प्रख्यापिताः याचिकाः तत्कालरूपेण सूचीबद्धं कर्तुं सहमति व्यक्तीकृता आसीत्। न्यायालयस्य समक्षं विभिन्नाः याचिकाः समानीताः सन्ति, यासु कथितम् अस्ति यत् यदि विशिष्ट गहन संशोधनं निर्देशितं कुर्वतः निर्वाचन निकायादेशस्य पृथकीकरणं न क्रियते तर्हि अनेन अनुचितरूपेण अनुचितप्रक्रियया च लक्षाधिकाः मतदातृणः स्वकीयैः प्रतिनिधिनिर्वाचनैः वञ्चिताः भवितुं शक्यन्ते। केन्द्रीय वित्तमन्त्री निर्मला सीतारमणवर्या एतत् विषयं प्रकाशितवती यत् बैंक क्षेत्राण्यतिरिच्य एनबीएफसी इति वित्तीय संस्थानानां ऋण प्रतिग्रहणस्य प्रथाः निष्पक्षतया सहानुभूतिपूर्णतया सम्मानजनकरूपेण च सञ्चालिताः कर्तव्याः। सहैव रिजर्व बैंकस्य निष्पक्ष व्यवहार संहिता सबलं रेखाङ्कितं कर्तव्यम्। सा नवदिल्ल्याम् एनबीएफसी इत्यस्य संगोष्ठीं सम्बोधयन्ती एतद् वक्तव्यं दत्तवती। मन्त्रिवर्या प्रोक्तवती यत् वित्तीय समावेशनस्य उपयोगः वित्तीय शोषणस्य रूपेण न विधातुं शक्यते। Financial inclusion cannot be used as a pretext for financial exploitation. Lending should be based on genuine needs and repayment capacity of the customers. Loans should not be aggressively marketed or pushed. These messages are going to be seriously taken because that's what is going to be the underlying strength of NBFCs in the years to come.
मन्त्रिवर्या एनबीएफसी इत्यस्मै शासनं वित्तीय संकट प्रबन्धनम् उपभोक्तॄणां च सुरक्षाम् एकीकृतं कर्तुम् अस्य आवश्यकतामपि रेखाङ्कितम् अकरोत्। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in इति वेबसाइट इत्यत्र अथ न्यूज़ ऑन एआईआर इति मोबाइल ऐप अपि उपलब्धो भविष्यति। प्रवर्तन निदेशालयः अवैध द्यूत क्रीडानुप्रयोगान् कथितरूपेण समर्थयितुं 29 संख्याकान् अभिनेत्रीन् प्रभावशालिनः जनान् यूट्यूब इत्यस्य विविधवाहिनीनां संचालकान् च विरुध्य धनशोधनस्य आरोपं प्रख्यापितवान्। एतादृशं कृत्य सार्वजनिकद्यूताधिनियमस्य उल्लङ्घनं करोति। चलच्चित्राभिनेतारः विजय देवरकोण्डा, राणा दग्गुबाती, प्रकाशराजः, निधि अग्रवालः, प्रणीता सुभाषः च तेषु जनेषु सम्मिलिताः सन्ति येषु प्रवर्तन निदेशालयेन आरोपः प्रख्यापितः अस्ति। धनशोधनाधिनियमस्य अन्तर्गतम् अन्वीक्षणं तेलंगाना आन्ध्रप्रदेशयोः प्रख्यापितायाः 5 प्राथमिक्याः आधारे कृतमस्ति। प्रवर्तन निदेशकेन एषः विषयः तदा समुत्थापितः अस्ति यदा एकः याचिकाकर्ता एतान् व्यक्तिविशिष्टान् प्रदर्शितं कुर्वद्भिः विज्ञापनैः प्रभावितो भूत्वा ₹1,300,000 हानेः आरोपः प्रख्यापितवान्। ऋतुविज्ञान विभागेन मध्यप्रदेश, छत्तीसगढ़, विदर्भ राज्येषु अग्रिमयोः दिवसद्वयोः वज्रपातेन सह प्रचण्डवृष्टेः ऑरेंज अलर्ट इति नारङ्गवर्णीय सञ्चेतना प्रसारिता अस्ति। ऋतुविभागेन दिल्लीनगरे तत्समीपस्थे च एनसीआर क्षेत्रे पंजाबे च आगामिषु 24 होरासु वर्षायाः कृतेऽपि ऑरेंज अलर्ट इति सञ्चेतना प्रसारिता। आकाशवाण्या सह चर्चायाम् आईएमडी इत्यस्य वरिष्ठवैज्ञानिकेन आरके जेनामणि इत्यनेन सूचितं यत् पश्चिम हिमराज्याणि समेत्य उत्तर पश्चिम भारते अपि प्रचण्डवृष्टिः निरन्तरं भविष्यति। Heavy rainfall continuing over northwest India, including western Himalayan states, covering Punjab, Haryana, West Uttar Pradesh, and also Himachal Pradesh. If we talk about the Delhi national capital, the highest was over Gurgaon, and for other part of northwest India, Jammu Kashmir, Jammu region has reported rain up to 170 millimeters. Arunachal Sirmoor reported 160 millimeters, very heavy rainfall, and also Punjab and Haryana reported more. महाराष्ट्रस्य विदर्भ क्षेत्रे प्रचण्डवृष्टाः जलाप्लवनम् अभवत्। राज्यसर्वकारः स्थितिं निकटतया निरीक्षते। मानसून इत्यस्य प्रभावः हिमाचलप्रदेशे निरन्तरं भवति। सामान्यजीवनं मुख्यतया प्रभावितमस्ति। राज्यस्य राजधानीं शिमलां समेत्य अधिकांशेषु भागेषु गतरात्रौ समारभ्य निरन्तरं वृष्टिः भवति। विगतासु 24 होरासु सिरमौर मण्डलस्य धौलाकुआं क्षेत्रे 68,100 मिलीमीटर परिमिता, तदनन्तरं बिलासपुर मण्डले 20,100 मिलीमीटर परिमिता वर्षा सञ्जाता। ऋतुविभागेन अद्य राज्यस्य अधिकांश भागेषु प्रचण्डवृष्टेः येलो अलर्ट इति पीतवार्णिकी सञ्चेतना प्रसारितास्ति। गुजरातस्य वडोदरा जनपदे नद्यः उपरि सेतुविखण्डन घटनायां मृतकानां संख्या समेध्य 15 यावत् सञ्जाता। 3 अन्येऽपि शवाः प्राप्ताः। यः पादरा नगरस्य गम्भीरा ग्रामस्य समीपे दशकचतुष्टय पुरातनस्य सेतोः भागः खण्डितः, येन अनेकानि वाहनानि महिसागर नद्यां पतितानि। घटनास्थले अद्यापि उद्धारकार्यं प्रचलति। जनपद प्रशासनं निरन्तरम् उद्धारकार्याणां निरीक्षणं कुर्वन् अस्ति। मुख्यमन्त्रिणा भूपेन्द्र पटेलेन अस्याः घटनायाः अन्वेषणस्य आदेशो प्रदत्तः अस्ति। 3 डेड बॉडीज रिकवर की है, तो अभी तक जो डेथ का टोल है अभी तक 15 हुआ है। इसके अलावा भी जो मिसिंग पर्सन है उसका लिस्ट भी हमारे पास है, जिसमें 3 मिसिंग पर्सन है। हमारी पूरी टीम यहाँ पर एटलीस्ट 10 अलग अलग एजेंसीज है जो इस रेस्क्यू ऑपरेशन में लगी हुई है, और कल सुबह से रात लेट नाइट तक उन्होंने कंटिन्यूअस काम किया है। अभी ज्यादातर 3 पॉसिबिलिटी है। इसके अलावा वेगनर और आइसर की डिटेल्स हम चेक कर रहे हैं, और उसकी डिटेल्स इसमें कितने परसेंट है उसकी डिटेल्स भी चेक कर रहे हैं। डिफिकल्टी यही है कि यहाँ पर कीचड़ का काफी लेवल है और उसमें कोई भी मशीनरी काम नहीं कर रही है, और यहाँ पर पूरी टीम लगी हुई है कि उसको कैसे निकाला जाए, और पूरी टीम कोऑर्डिनेशन में काम कर। टेस्ट क्रिकेट क्रीडायाम् एंडरसन तेंदुलकर ट्रॉफी इति स्पर्धायाः तृतीया टेस्ट क्रीडा भारत इंग्लैण्डयोः मध्ये लण्डनस्य लॉर्ड्स क्रीडाङ्गणे प्रचलति। इंग्लैण्डस्य दलस्य दलनायकेन बेन स्टोक्स इत्यनेन पणकं विजित्य प्रथमं क्रीडनं चितम्। इति वार्ताः।